लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे देङ्घ्रीमं स्मरामि यत्र योगेश्वरः कृष्णो यत्र पार्थो धनस्धरः श्रीर्विजयो भूतर्ध्रुवाणि सकलकल्याणभाजनं यत्र जायते पुरुषोत्तमजन्नित्यं प्रजां शरणं सर्वदा सर्वकार्येषु नास्ति केशावमङ्गलं येषां भजस्व भगवान् मङ्गलायतनो हरिः लाभस्तेषां जगस्तेषां कुलस्तेषां पराभवः जीवनस्यामो हृदयस्थो जनार्दनः हर्तारं सर्वसम्पदः श्रीरामं भूयो भूयो नमामि नारायणाभ्यां नमः श्रीरामाभ्यां नमः भूनीलासमेतश्री श्रीनिवासपरब्रह्मणे नमः अनन्तकर्ण विश्वक्सेनाज भक्तपरिवारेभ्यो नमः राजद्वारपालकेभ्यो नमः निर्विघ्नमूर्तिभ्यो नमः पूर्वाचार्येभ्यो नमः वैष्णवेभ्यो महाभागवतेभ्यो नमः कुर्यात् दर्भेष्वासीनो दर्भां धारयमानः पवित्रपाणिः दुष्प्राणानायम्यः पृथिव्याः वेरोः पृच्छर्मिः पूर्वो देवता सुकलं छन्दः आसने विनियोगः अनन्तासनाय नमः परमस्य परब्रह्मऋषिः परमात्मा